क्षमरिष्टने महद्भूतम् स्वायतम् देवतानाम् असुरभ्यमिन्द्र सखम् समस्तु ब्रज सोनावमिवारेम अम्होमुजमाङ्गिरसङ्गलिन् स्वस्त्या श्रेयम् मनसा चतार्क्ष्यम् प्रयतवाणिशरणम् प्रपद्ये स्ति सम्बाधे स्वभजन्नो अस्तु सहस्रशीरुषा पुरुषाः सहस्रपाथ भूमिम् विश्वतो वृत्त्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वम् यद्भूतम् यच्च भव्यम् उतामृतत्वस्येषानाभिरोहति एतावानस्य महिमा ज्यायागश्च पुरुषः आदोऽस्य विश्वा भूतानि त्रिपादोर्ध्वौ धयेत्पुरुषः आदोऽस्येह भवात् पुनः ततो विश्वम् शासनान सभे अभि तस्मात् विराड जायत विराजो अधिपुरुषः जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः पुरुषेण हविष देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यम् ग्रीष्म इत्मः शरद्धविः तै यज्ञम् भरेषि प्रोक्षन्नो जातमग्रतः तेन देवा अयजन्त ऋषयश्चे तस्माद्यज्ञात् सर्वभूतः मृतम् वृषभाज्यम् पशो गुस्तागुश्चक्रे वायव्यानो अरण्याम् ग्राम्याश्चे तस्माद्यज्ञात् सर्वभूतः स्वामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् तस्मादजायत तस्मादश्वा अजायन्त केचो भयादतः गावोह जज्ञिरे तस्मात् तस्माज्जात अजावयः यत्पुरुषम् व्यदधुः मुखम् किमस्य कौ बाहु ऊरुपादामुच्येते ब्राह्मणोऽस्य मुखमासीत् आहूराजन्यः कृतः ऊरु तदस्य यद्वैश्य ॐ तदेव लग्नम् सूर्यम् అలానే మీరు ఉత్తరానికి వేయండి ప్రశాంత్ రెడ్డి గారు అదే ఉత్తరానికి అంతే అండి అంతే ఫైవ్ టైమ్స్ పూర్ణే త్వంత సదా పూర్ణే సర్వసందోహలక్షణే పూర్ణానాన్నే శిలాజై నమః భద్రే త్వంత సదా భద్రే సందోహలక్షణే
सर्वं संपूर्णमेवात्र पुरुषांगिरदस्पते सर्वसंदोहलक्षणे सर्वं संपूर्णमेवात्र कुरुष्वांगिरसस्पते पूर्णानामनेशलाजै नमः तदेव लक्ष्मीकृतनं तदेव तारावलं चंद्रफलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे तेऽङ्घ्रियुगं स्मरामि ओम येन शोकायतनयाय धान्यामहे राधो विश्वाजुसौ भगम् अक्षिदम् अस्मभ्यं दद्धत्वन यद्वयीमहे राधो विश्वाजु सौभगम् ओम ओम आप्याजस्व समेतुते विश्वतस्वमवृष्णियं भवावाजस्य संगते सुमतिन्दमसोम विश्वाभिरूतिभिः भवान सप्रथस्तमः ृणोति ब्राह्मण सम्राजन्मसी पात्रं मधो पूर्णं दधाति मधुव्योतानीति एकधा ब्रह्मण उपहरति एकधैव यजमान आजस्तेजो दधाति नमः मङ्गलैः कर्पूरमङ्गलनीराजनं दर्शयामि विज्ञान्ते शुद्ध आत्मनीयमाचरणं फला पुष्पायाश्च पुष्पिणेः बृहस्पति प्रसोतास्तानो मुञ्चन्त्वं हसः फलनीर्या पुष्पायाश्च पुष्पिणेः बृहस्पति प्रसोतास्तानो मुञ्चन्त्वं हसः Thank you.
దయచేసి అందరూ కూడా ఎక్కడ వాళ్ళు అక్కడ కూర్చోవాలి ఎక్కడ వాళ్ళు అక్కడ కూర్చోవాలి మరి సీఎం గారు కూడా కూర్చున్నారు దయచేసి ఎక్కడ వాళ్ళు అక్కడ కూర్చోవాలి చోపలాట చేయొద్దండి కోఆపరేట్ చేయాలి ఎక్కడ వాళ్ళు అక్కడ వెనక జరగాలి ఇంకా జరుపు ఎనకా జరుపు వెనక राकेश राकेश इनका कुछ इनका जरा